स्वरूपा छन्दोऽव्योऽद्यमृताः सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विसर्जनम् जिह्वा मे मधुमत्तमा कर्णाभ्यम्भोरिविश्वम् ब्रह्मणकोशोऽसि मेधया पीतः सुतं मे गोपाय. Continuity from there. Whatever we said, the same thing. Yaschandasam Rishabhacha. Avahanti vitanmana. Avahanti vitanmana. Avahanti vitanmana. Sikulya. Yaschandasa. Kurvana chiramahatmanah. Kurvana chiramahatmanah. Kurvana chiramahatmanah. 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 Vasagam simamagavascha. Annapane cha sarvada. Annapane cha sarvada. Annapane cha sarvada. Tato me shriyamavaha. Lomasham pashubhis sahaswaha. Lomasham pashubhis sahaswaha. Lomasham pashubhis sahaswaha. Amayantu. Brahmacharina swaha. Brahmacharina swaha. Brahmacharina swaha. Yashojane sa niswaha. Yashojane sa niswaha. Yashojane sa niswaha. Swaha. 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 Shreyan vasya sosa niswaha. Shreyan vasya sosa niswaha. Sariya gets going. Both of you hear properly. Shreyan vasya sosa niswaha. Shreyan vasya sosa niswaha. Shreyan vasya sosa niswaha. Swaha. Madle hakara, apru hakara varde. Swaha. Renda vishi hakara varkudade. Swaha. Apdi vardu. Tantva bhaga. Pravisha niswaha. Samabhaga pravisha swaha. Samabhaga pravisha swaha. Samabhaga pravisha swaha. Tasmin sahasrashake. Tasmin sahasrashake. Tasmin Sahasrashake. Tasmin
सहस्रशाके तस्मिन् सहस्रशाके निभगाहं त्वयि मृजे स्वाहा निबगाहं त्वयि मृजे स्वाहा निबगाहं त्वयि मृजे स्वाहा यतापः प्रवतायन्ति यथा प्रवतायन्ति यथा प्रवतायन्ति यथा मासा आहर्चरम् यथा मासा अहर् यथा मासा आहर्जरम् यथा मासार्जरम् मासा आहर्जरम् मासा अहर्जरम् मासा अहर्जनम् यथा मासा आहर्जरम् यथा मासा अहर्जरम् यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणा एवं मां ब्रह्मचारिणः एवं मां ब्रह्मचारिणः धातरायन्तु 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 सर्वतः स्वाहा सर्वतः स्वाहा सर्वतः स्वाहा प्रतिवेशोऽसि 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 प्रमाभाहि प्रमापद्यस्व प्रमाभावि प्रमापद्यस्व प्रमाभावि प्रमापद्यस्व भूर्भुवः सुवः भूर्भुवः सुवः भूर्भुवः सुवः इति वा एतास्तिस्रः इति वा एतास्तिस्रः इति वा एतास्तिस्रः व्याहृतयः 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 तासामुहस्मैताम् तासामुहस्मैताम् चतुर्थीम् चतुर्थीम् महाचमस्य प्रवेदयते प्रवेदयते महाचमस्य प्रवेदयते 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 मह इति तद्ब्रह्म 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 स आत्मा आत्मा स आत्मा अंगान्यन्या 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 देवताः देवताः भूरिति वा भूरिति वा भूरिति वा अयं लोकः अयं लोकः अयं लोकः भुव इत्यन्तरिक्षम् भुव इत्यन्तरिक्षम् भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः सुवरित्यसौ लोकः सुवरित्यसौ लोकः मह इत्यादित्यः महाइत्यादित्यः महाइत्यादित्यः आदित्येन वाव सर्वे आदित्येन वाव सर्वे लोका महीयन्ते
लोकामहीयन्ते भूरिति वा अग्निः भूरिति वा अग्निः भूरिति वा अग्निः भुव इति वायुः भुव इति वायुः भुव इति वायुः सुवरित्यादित्यः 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 मह इति चन्द्रमाः चन्द्रमसा वाव वाव चन्द्रमसा वाव सर्वाणि ज्योतिगंषि सर्वाणि ज्योतिगंषि महीयन्ते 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 भोरिति वा रुचः भूरिति वा रुचः भूरिति वा रुचः भुव इति सामानि भुव इति सामानि भुव इति सामानि सुवरिति यजुगंषि सुवरिति यजुगंषि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भोरिति वै प्राणः भूरिति वै प्राणः भूरिति वै प्राणः भुव इत्यपानः भुव इत्यपानः भुव इत्यपानः सुवरिति व्यानः सुवरिति व्यानः मह इत्यन्नम् महीयन्नम् अन्नेन वाव सर्वे प्राणमहीयन्ते तावायेताः चतस्रश्चतुर्धा चतस्रश्चतुर्धा चतस्रश्चतस्रः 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 व्याहृतयः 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 तायो वेद स वेद ब्रह्म सर्वे एस्मै देवा बलिमा वहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन् अयं पुरुषः
तस्मिन्नेनं पुरुषः मनोमयः मनोमयः अमृतो हिरण्मयः अमृतो हिरण्मयः अन्तरेण तालुके तालुके य एष स्तन इवावलम्बते इवावलम्बते सेन्द्रयोनिः सेन्द्रयोनिः यत्रासौ केशान्तो केशान्तो विवर्तते विवर्तते व्यपोह्य शीर्षकपाले व्यपोह्य शीर्षकपाले व्यपोह्य व्यपोह्य அங்கிருந்துக்க கான்சென்ட்ரேஷன் இங்கிக்கிட்டோம் யாரோ வர போறா டோன்ட் லுக் அட் தட் கான்சென்ட்ரேட் ஹியர் शीर्षकपाले शीर्षकपाले भूरित्यग्नौ भूरित्यग्नौ प्रतितिष्ठति प्रतितिष्ठति भुव इति वायौ भुव इति वायौ सुवरित्यादित्ये सुवरित्यादित्ये मह इति ब्रह्मणि मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामम् मन आनन्दम् शान्ति समृद्धममृतम् इति प्राचीन योग्योपास्व पृथिव्यन्तरिक्षम् द्यौर्दिशः
ज्योतिषः अवान्तरदिशाः अवान्तरदिशाः अवान्तरदिश सरी केट्को अवान्तरदिशाः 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 अग्निर्वायुरादित्यः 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 वायुरादित्यः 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 चन्द्रमा नक्षत्राणि चन्द्रमा नक्षत्राणि चन्द्रमा नक्षत्राणि आपवोषधयः आपौषधयः वनस्पतय आकाश आत्मा वनस्पतय आकाश आत्मा वनस्पतय आकाश आत्मा इत्यधिभूतम् इत्यधिभूतम् अथाध्यात्मम् अथाध्यात्मम् प्राणो व्यानः प्राणो व्यानः अपानवुदानः अपानउदानः समानः समानः चक्षुश्रोत्रम् चक्षुश्रोत्रम् मनोवाक् मनोवाक् त्वक्चर्म त्वक्चर्म मागं सर्गस्नावास्ति माघं सर्गस्तावास्ति मज्जा मज्जा एतदधिविदाय एतद्विदाय ऋषिरवोचत् ऋषिरवोचत् आन्तं वा पान्तं वा इदगं सर्वम् इदं सर्वम् आन्तेनैव पान्तेनैव पाङ्कग्गस्पृणोतीति पान्तग्गस्पृणोतीति ओमिति ब्रह्म ओमिति ब्रह्म ओमितीदगं सर्वम् ओमितीदगं सर्वम् ओमित्येतदनुकृति ओमित्येतदनुकृति हस्मवा अस्मवा अप्योश्रावयेत्य अप्योश्रावयेत्य श्रावयन्ति श्रावयन्ति ओमिति सामानि ओमिति सामानि गायन्ति ओगं सोमिति शस्त्राणि शगं सन्ति शस्त्राणि शगं सन्ति ओमित्यध्वर्युः ओमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रम्
ओमित्यग्निहोत्रम् ओमित्यग्निहोत्रम् अनुजानाति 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 ओमिति ब्राह्मणः ओमिति ब्राह्मणः ओमिति ब्राह्मणः प्रवक्षन्नाः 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 ब्रह्मोपाप्नवानीति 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 ब्रह्मैवोपाप्नोति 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 कृतं च स्वाध्याय कृतं च स्वाध्याय कृतं च स्वाध्याय प्रवचने च प्रवचने च नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयासं कर्णयो श्रुतं माच्योढ्वं ममामुष्यमो हरिः ओम श्रीकृष्णार्पणमस्तु।